वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य नवेति विभाषा इति सूत्रस्य द्वितीयः अंशः मया पाठ्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते ते संग्रहेण मया उच्यन्ते। साध्वनुशासने अस्मिन् शास्त्रे विभाषा तस्य साधुत्वम् इति वार्तिकम्। द्वेधा अप्रतिपत्तिः इति वार्तिकम्। कार्येषु युगपदन्वाचय यौगपद्यम् इति वार्तिकम्। एवं आचार्यदेशशीलनेन च तद्विषयत्वम् इति वार्तिकम्। तत्कीर्तने च द्वेधा अप्रतिपत्तिः अशिष्यो वा विदितत्वात् इति वार्तिकम्। सूत्रप्रत्याख्यानम्। अनन्तरम् अप्राप्ते त्रिसंशयाः इति वार्तिकेन अप्राप्त विभाषाः आरब्धाः द्वन्द्वे च विभाषाजसि इति तत्र प्रथमम् उदाहरणं। प्राप्ते च इति वार्तिकेन प्राप्त विभाषाः प्रोक्ताः। विभाषा विप्रलापे इति तत्र उदाहरणम्। उभयत्र उभयत्र इति वार्तिकेन उभयत्र विभाषाः प्रोक्ताः। हृक्रोरन्यतरस्याम् इति तत्र प्रथमम् उदाहरणम्। इदानीम् अस्य सूत्रस्य उपोद्घातः संग्रहेण मया उच्यते। महाभाष्ये साध्वनुशासने अस्मिन् शास्त्रे विभाषा तस्य साधुत्वम् इति वार्तिकम् आरब्धम्। इदं वार्तिकं शब्दनित्यत्वपक्षं मनसि स्वीकृत्य उक्तमिति अस्माभिः भावनीयम्। साध्वनुशासने अस्मिन् शास्त्रे विभाषा तस्य साधुत्वं स्यात्। उदाहरणं तत्र महाविभाषाधिकारेण समासः विकल्प्यते। एवञ्च समासस्य विभाषा इत्युक्तौ विभाषा समासस्य साधुत्वं स्यात्। तच्च नेष्टं। शब्दनित्यत्वपक्षे अयं दोषः। द्वेधा अप्रतिपत्तिः। शब्दानां द्वेधा प्रतिपत्तिः इष्टा। तत्र विभाषास्वेः इत्युक्तौ शुशावा शिश्वाय इति द्वेधा प्रतिपत्तिः इष्टा। तत्र संप्रसारणस्य विभाषा इति नोक्तं, विभाषा साधुत्वम् इत्युक्तम्। एवञ्च द्वेधा शब्दानां प्रतिपत्तिः न स्यात् इति अपरः दोषः शब्दनित्यत्वपक्षे। शब्दकार्यत्वपक्षे शब्दाः कार्याः इति पक्षे अयं दोषः नास्ति इति उक्तं। तस्य अंशस्य अध्यापनसन्दर्भे अहम् अवश्यं वदामि। एवं शब्दकार्यत्वपक्षे कार्येषु युगपदन्वाचय यौगपद्यम् इत्युक्तम्। शब्दकार्यत्वपक्षे युगपत् अन्वाचयेन च यदुच्यते तस्य युगपद्वचनता प्राप्नोति। युगपत् उच्यते इत्यस्य तव्यत्तव्यानीरः इत्युदाहरणम्। अन्वाचयेन उच्यते इत्यस्य ढक्चमण्डूकात् इत्युदाहरणम्। तत्र यौगपद्यं प्राप्नोति, युगपद्वचनता प्राप्नोति इति शब्दकार्यत्वपक्षे दोषः उक्तः। सः दोषः यद्यपि वारितः परन्तु अन्ततः शब्दकार्यत्वपक्षे दोषं प्रदर्श्य शब्दनित्यत्वपक्ष एव समर्थितः महाभाष्ये। आचार्य देशशीलनेन च तद्विषयत्वम् इति वार्तिकं
तत्कीर्तने च द्वेधा अप्रतिपत्तिः इति विषयः तत्र प्रतिपादितः वर्तते। तत्र अस्य वार्तिकस्य अर्थः संपूर्णतया तस्य अंशस्य अध्यापन संदर्भे अहं स्पष्टतया वदामि। अनन्तरम् अशिष्यो वा विदितत्वात् इति प्रत्याख्यानपरं वार्तिकम् आरब्धं। नाम सूत्रस्य प्रत्याख्यानम् अनेन वार्तिकेन प्रतिपादितं वार्तिककारैः। अनन्तरम् अप्राप्ते त्रिसंशयाः इति वार्तिकेन अप्राप्तविभाषाः उक्ताः, द्वन्द्वे च विभाषा जसि इति तत्र प्रथमोदाहरणं दत्तं। प्राप्ते च त्रिसंशयाः इत्यनुवर्तते, प्राप्तविभाषाः उक्ताः, विभाषा विप्रलापे इति तत्र प्रथमोदाहरणम्। उभयत्र त्रिसंशयाः इत्यनुवर्तते, तत्र उभयत्र विभाषाः प्रोक्ताः, हृक्रोरण्यतरस्यामिति तत्र प्रथमोदाहरणं दत्तं। साध्वनुशासनेऽस्मिन् शास्त्रे विभाषा तस्य साधुत्वम् इति वार्तिकम् आरचितं महाभाष्ये। शब्दनित्यत्वपक्षे अयं दोषः इति भावनीयम्। साध्वनुशासने अस्मिन् शास्त्रे यस्य विभाषा क्रियते स विभाषा साधुः स्यात्। समासश्चैव हि विभाषा क्रियते, तेन समासस्यैव विभाषा साधुत्वं स्यात्। शास्त्रस्य साधुत्व प्रतिपादनात् साधुत्वस्यैव प्राधान्यात् साधुत्वस्यैव विकल्पेन संबंधः स्यात्, न तु तदंगभूतानां समास संज्ञादीनां विकल्पेन संबंधः। ततश्च किं लभ्यते, विभाषाश्वेः इत्यस्य अयमर्थः स्यात्, विभाषा स्वयतेः साधु संप्रसारणं भवति, पक्षे तु असाधु इति शब्दनित्यत्वपक्षे अयं दोषः आशंकितः। भवतु यः साधुः भवति स एव प्रयोक्ष्यते, असाधुः नैव प्रयोक्ष्यते, को दोषः इति चेत् उच्यते। अय भोः तथा न वक्तव्यम्। न चैव हि कदाचित् राजपुरुषः इत्येतस्य असाधुत्वम् इष्यते। कैरपि राजपुरुषः इत्ययं शब्दः असाधुः इति नोच्यते। अतः सर्वदा तस्य साधुत्वम् अभिमतं, न तु उभयरूपत्वम् इति कयटः। साधुरूपत्वम् असाधुरूपत्वम् इति राजपुरुषशब्दस्य कदापि नैव वक्तुं शक्यते। अत्र उद्योते नागेशेन एवमुक्तं, सादृश्यात् असाधु त्याग पुरस्सरं साधूपादानं दुष्करम् इत्यपि बोध्यमिति उद्योते नागेशेन उक्तम्। साध्वनुशासने इत्यादि वार्तिकेन उक्तः अयं दोषः शब्दनित्यत्वपक्षे इति विभावनीयम्। द्वेधा अप्रतिपत्तिः इति अपरः दोषः शब्दनित्यत्वपक्षे उक्तः। द्वैधं शब्दानाम् अप्रतिपत्तिः स्यात्, इच्छामश्च पुनः विभाषा प्रदेशेषु शब्दानां द्वैधं प्रतिपत्तिः स्यादिति एतच्च न सिद्ध्यति इति भाष्यम्। एवञ्च शब्दनित्यत्वपक्षे अयं द्वितीयः दोषः शब्दानां द्वेधा अप्रतिपत्तिः। साधुत्व विकल्पेनैव विभाषाग्रहणस्य उपयुक्तत्वात् शिश्वियतुः इत्यादि रूपं न सिद्ध्येति इत्यर्थः। विभाषा स्वयतेः इत्यत्र विभाषा स्वयतेः
साधु संप्रसारणं भवति इत्युक्तं किल। तत्र साधुत्व विकल्पेनैव विभाषाग्रहणं चरितार्थम्। सुषावा इति रूपस्य साधुत्व प्रदर्शनेनैव तत्सूत्रं चरितार्थम्। कथं शिश्वयतुः इति रूपं सिद्ध्येत्? तदपि रूपम् अस्माकमिष्टं, परन्तु तन् न सिद्ध्यति अस्मिन् शब्दनित्यत्वपक्षे इति अयं द्वितीयः दोषः उक्तः। द्वेधा अप्रतिपत्तिः इति शब्दनित्यत्वपक्षे दोषः उक्तः किल। शब्दकार्यत्वपक्षे तु अयं दोषः नास्ति इति इदानीं प्रतिपाद्यते। यस्य पुनः कार्याः शब्दाः अर्थात् अनित्याः शब्दाः विभाषा असौ समासं निर्वर्तयति। येन शब्दाः कार्याः इत्युच्यते सः एवं मन्यते। व्याकरणेन शब्दाः उत्पाद्यन्ते, अतः तन्मतेन विभाषाग्रहणेन अपूर्वत्वेन विधेयत्वात् संप्रसारणमेव विकल्प्यते इति द्वैधं प्रतिपत्तिः शब्दानां सिद्ध्यति। शब्दकार्यत्वपक्षे शब्दकार्यत्ववादि पक्षे वा शब्दानां द्वैधं प्रतिपत्तिः सिद्ध्यति। शब्दनित्यत्ववादि पक्षे तु शब्दानां द्वैधं प्रतिपत्तिः न सिद्ध्यति। इदानीं शब्दनित्यत्ववादिना उच्यते अयि भोः अस्माकं पक्षेपि न दोषः। कथं? विभाषाग्रहणेन साधुत्वं नाभिसंबध्यते। किं तर्हि? समाससंज्ञा अभिसंबध्यते। समास इत्येषा संज्ञा विभाषा भवति। तद्यथा मेध्यः पशुर्विभाषितो मेध्यो अनड्वान् विभाषितः इति प्रयोगः। तत्र नैतद्विचार्यते अनड्वान् नानड्वान् इति, किन्तु किं विचार्यते? आलब्धव्यो वा नालब्धव्यो वा इति। अतः शब्दनित्यत्ववादि पक्षेपि द्वेधा प्रतिपत्तिः इति दोषः नास्ति इति प्रतिपादितं। कार्येषु युगपद अन्वाचय यौगपद्यम् इति वार्तिकम्। इदानीं शब्दनित्यत्ववादी कार्यपक्षे दूषणमाह कार्येष्विति। शब्दाः कार्याः इति यद्युच्यते तदा युगपत् अन्वाचयेन च यदुच्यते तस्य युगपद्वचनता प्राप्नोति। कुत्र युगपदुक्तं तव्यत्तव्या नीयरः, कुत्र अन्वाचयेन उक्तं ढक् च मण्डूकात् इति। यस्य पुनः नित्याः शब्दाः तदा नैष दोषः। प्रयुक्तानाम् असौ साधुत्वमन्वाचष्टे। अतः युगपद्वचनता प्राप्तिः तस्य मते नास्ति। कस्य मते? शब्दनित्यत्ववादि मते। शब्दकार्यत्वपक्षे तु अयं दोषः वर्तते। कार्येषु युगपदन्वाचय यौगपद्यम् इति शब्दकार्यत्वपक्षे दोषः उक्तः किल, परन्तु सः दोषः नास्ति। अयि भोः प्रत्ययः परश्च इत्यधिकारः अस्ति किल। प्रत्ययः परो भवति इत्युक्तं किल।
न च एकस्याः प्रकृतेः अनेकस्य युगपत्परत्वेन संभवो अस्ति। अयि भोः तव्यत्तव्यानीयरः इति सूत्रेण तव्यत्प्रत्ययः तव्यप्रत्ययः अनीयर्प्रत्ययश्च विहिताः। एकस्मादेव एकः धातुः स्वीक्रियतां क्रुञ् धातुः। एकस्मादेव क्रुञ् धातोः एते त्रयः प्रत्ययाः युगपत्परत्वेन कथं वा भवितुमर्हन्ति? एवमेव अन्वाचयेन यत्रोक्तं ढक् च मण्डूकादिति। ढक् प्रत्ययः अण् प्रत्ययः कथं मण्डूक शब्दात् युगपत्परत्वेन भवेताम्? अतः शब्द कार्यत्व पक्षे अयं दोषः नास्ति किल इत्युक्तौ शब्द नित्यत्ववादिना उच्यते। अयि भोः एकस्याः प्रकृतेः सर्वे भवन्तीति अस्माभिः नैवोच्यते, किन्तु कर्तव्यमिति प्रयोक्तव्ये करणीयमित्यादि शब्दानामपि प्रयोगः प्राप्नोति। यदा तव्यत् प्रत्ययेन कर्तव्यमिति प्रयोगः समनन्तरमेव अनीयर् प्रत्ययेन करणीयमिति शब्दस्यापि प्रयोगः स्यात्। शब्द कार्यत्ववादिना उच्यते अयि भोः नैष दोषः। शब्द कार्यत्ववादिनाम् अस्माकं मतेऽपि नैष दोषः। कुतः? अर्धगत्यर्थः शब्द प्रयोगः अर्धं सम्प्रत्याययिष्यामीति शब्दः प्रयुज्यते। तत्र एकेन तस्य अर्धस्य उक्तत्वात् द्वितीयस्य तृतीयस्य च प्रयोगेण न भवितव्यम् उक्तार्थानाम् अप्रयोगः इति। कर्तव्यम् इति शब्दः प्रयुक्तः तावता अलम्। यः अभिमतः अर्थः सः सिद्ध एव कर्तव्यमिति शब्देन। पुनः तस्यैव अर्थस्य प्रतिपादकः यः अन्यः शब्दः करणीयमिति शब्दः सः किमर्थं प्रयोक्तव्यः? उक्तार्थानाम् अप्रयोगः इति न्यायः वर्तते किल। अतः कर्तव्यमिति प्रयोगानन्तरं करणीयमिति शब्दस्य प्रयोगापत्तिः नैव अस्ति। आचार्यदेशशीलनेन च तद्विषयत्वम् इति वार्तिकमारब्धं महाभाष्ये। शब्दाः कार्याः इति पक्षे दोषः उच्यते आचार्येति। आचार्यदेशशीलनेन च इति वार्तिके शीलनं नाम संकीर्तनम्। आचार्य संकीर्तनेन देश संकीर्तनेन च यदुच्यते तस्य तद्विषयता प्राप्नोति। इको ह्रस्वोऽज्ञो गालवस्य इति सूत्रं वर्तते। तत्र गालवाचार्य संकीर्तनेन ह्रस्वः विहितः। ग्रामण्यः पुत्रः ग्रामणिपुत्रः इति प्रयोगः क्रियते अस्माभिः। एवं प्राचामवृद्धात् फिन् बहुलम् इति देश संकीर्तनेन फिन् प्रत्ययः विहितः। ग्लुचुकायनिः इति रूपं भवति। इदानीं गालवा एव हि ह्रस्वान् प्रयुञ्जीरन् प्राक्षु चैव हि फिन् स्यात्। एवं रीत्या शब्दानित्यत्ववादि पक्षे अयं दोषः वर्तते। तद्यथा जमदग्निर्वा एतत् पञ्चममवदानमवाद्यतु इति। अवाद्यतु इत्युक्तौ गृह्णीयात् इत्यर्थः। जमदग्निर्वा इति प्रयुक्तम्, अतः तस्मात् नाजामदग्न्यः पंचावत्तं जुहोति इति उदाहरणमपि अत्र दत्तं। कुत्र?
यत्र गालवग्रहणं देशग्रहणं च वर्तते तत्र शब्द अनित्यत्ववादि पक्षे यः दोषः उक्तः तस्य तादृशम् उदाहरणं जमदग्निर्वा इति दत्तम् इति भवद्भिः विभावनीयम्। यस्य पुनः नित्याः शब्दाः गालवग्रहणं तस्य पूजार्थं भवति, देशग्रहणं च कीर्त्यर्थं भवति। अयि भोः, शब्दाः कार्याः इति पक्षेऽपि न दोषः। यस्यापि कार्याः शब्दाः तस्यापि गालवग्रहणं पूजार्थं भवेत्, देशग्रहणं च कीर्त्यर्थं भवेत्। एवञ्च शब्दानित्यत्ववादि पक्षे अयं दोषः इति कथं वक्तुं शक्यते? शब्दाः कार्याः इति पक्षे किञ्चित् दोषणमुच्यते। तत्कीर्तने च द्वेधा अप्रतिपत्तिः इति। अयि भोः, भवद्भिः किमुक्तं? शब्दकार्यत्वपक्षेऽपि गालवग्रहणं पूजार्थं, देशग्रहणं च संकीर्तनार्थम् इति भवद्भिरुक्तं किल? तत्कीर्तने च द्वैधं शब्दानाम् अप्रतिपत्तिः स्यात्। इच्छामश्च पुनः आचार्यग्रहणेषु देशग्रहणेषु च द्वैधं शब्दानां प्रतिपत्तिः स्यादिति। तच्च न सिद्ध्यति। कथमित्युक्तौ कार्यवादि पक्षे अयमर्थः भवति। यस्मात् गालवेन ह्रस्वत्वं प्रयुक्तं तस्मात् ह्रस्वत्वं प्रयोक्तव्यम् इति। एवञ्च किमागतं? ह्रस्वत्वस्य विकल्पो न स्यात्। नित्यत्ववादि पक्षे तु अयं दोषः नास्ति। तस्मिन् पक्षे गालवः ह्रस्वत्व स्मर्ता, अन्यः दीर्घस्य स्मर्ता इति स्मृत्यन्तरानुसन्धानद्वारेण विकल्पः सिद्ध्यति। अतः शब्दनित्यत्वपक्ष एव युक्तः इति अत्र महाभाष्ये अयं पक्षः समर्थितः। अशिष्यो वा विदितत्वात् इति वार्तिकेन इदं सूत्रं प्रत्याख्यातम्। अशिष्यो वा पुनरयं योगः किं कारणं विदितत्वात्। यदनेन योगेन प्रार्थ्यते तस्यार्थस्य विदितत्वात् इत्यर्थः। अयि भोः, येपि एतां संज्ञां नारभन्ते तेपि विभाषा इत्युक्ते अनित्यत्वम् अवगच्छन्ति किल। अपि च याज्ञिकाः खल्वपि विभाषा संज्ञाम् अनारभमाणाः विभाषा इत्युक्ते अनित्यत्वम् अवगच्छन्ति किल। तद्यथा मेध्यः पशुर्विभाषितो मेध्यो अनड्वान् विभाषितः इति। किं गम्यते? आलब्धव्यो नालब्धव्य इति गम्यते। आचार्यः खल्वपि संज्ञाम् आरभमाणः भूयिष्ठमन्यैरपि शब्दैः एतमर्थं सम्प्रत्याययति। बहुलम् अन्यतरस्याम् उभयधा वा एकेषाम् इति। एवञ्च सूत्रमिदं प्रत्याख्यातमिति मन्तव्यम्। इदानीम् इदं वार्तिकम् आरब्धम् अप्राप्ते त्रिसंशयाः इति। इदं वार्तिकम् अधिकारस्वरूपमिति भवद्भिः ज्ञातव्यम्। वार्तिकस्य अयमर्थः। इत उत्तरं प्रोच्यमानाः विभाषाः अप्राप्तविभाषा भवन्ति। त्रिसंशयास्तु ताः विभाषाः भवन्ति। प्राप्ते अप्राप्ते उभयत्र वेति।
ద్వంద్వే చ విభాషా జసి ఇతి ప్రకరణోపలక్షణార్థం ఏతదుపాత్తం ప్రథమ చరమ తయాల్పార్థ కతిపయ నేమాశ్చ ఇది సూత్రం. సూత్రస్య అయమర్థః ఏతే జసః కార్యం ప్రతి ఉక్త సంజ్ఞాః వా స్యుః ఇతి సూత్రస్య అర్థః. ప్రథమే ప్రథమాః ఇది రూపద్వయం భవతి. ప్రథమా జస్ ఇతి స్థితే అనేన సూత్రేణ సర్వనామ సంజ్ఞా పక్షే జససి ఇతి సూత్రేణ షి ఆదేశే ప్రథమే ఇతి రూపం భవతి. సర్వనామ సంజ్ఞాయాః అభావపక్షే ప్రథమయోః పూర్వసవర్ణః ఇతి సూత్రేణ పూర్వసవర్ణ దీర్ఘే ప్రథమాః ఇతి రూపం భవతి. కేవలం జసి ఇయం వైకల్పిక సర్వనామ సంజ్ఞ, శేషం సర్వం రామవద్ భవతి. అత్ర నామ అస్మిన్ సూత్రే తయః ప్రత్యయః గ్రాహ్యః. అతః తయ ప్రత్యయేన తయ ప్రత్యయాంతాః గ్రాహ్యాః. ద్వితయే ద్వితయాః ఇత్యాది రూపాణి భవంతి. ద్వితయ శబ్దాత్ జసి వికల్పేన సర్వనామ సంజ్ఞాయాం జససి ఇతి సూత్రేణ షి ఆదేశే ద్వితయేతి రూపం భవతి. సర్వనామ సంజ్ఞాయాః అభావపక్షే ప్రథమయోః పూర్వసవర్ణః ఇతి సూత్రేణ పూర్వసవర్ణ దీర్ఘే ద్వితయాః ఇతి రూపం భవతి. ప్రథమచరమేత్యస్మిన్ సూత్రే తయగ్రహణే సంశయః. తత్ర తయ శబ్దేన ప్రయోజనం సర్వనామావ్యయ సంజ్ఞాయామితి వార్తికేన తయాంతం గృహ్యతే ఇతి భవద్భిః జ్ఞాతవ్యం. ఇదానీం ప్రథమచరమేత్యస్మిన్ సూత్రే తయగ్రహణే సంశయः అస్తి. ప్రథమచరమేతి సూత్రే తయగ్రహణే సంశయः ఇతి మయా ఉక్తం కిల. తత్ర సంశయత్రయం మయా ఉపపాద్యతే. ప్రథమచరమ తయాల్పార్థేతి సూత్రే సర్వాదీని ఇత్యనువర్త్య సర్వాదిగ్రహణేన తయాంతం యది విశేష్యతే తదా ఉభయశబ్దస్య సర్వాదీని సర్వనామాని ఇతి సూత్రేణ నిత్యం ప్రాప్తా యా సర్వనామ సంజ్ఞా సా ప్రథమచరమ తయాల్పార్థేతి సూత్రేణ విభాష్యతే ఇతి ఇయం ప్రాప్త విభాషా భవతి. యది ప్రథమచరమేతి సూత్రే సర్వాదీనీతి నానువృత్తం ఉభయశబ్దస్య చ పూర్వ విప్రతిషేధేన సర్వాదీనీతి సూత్రేణ నిత్యమేవ సర్వనామ సంజ్ఞా క్రియతే తదా ఉభయశబ్దేతర ద్వితయాది శబ్దస్య ప్రథమచరమేతి వికల్పేన సంజ్ఞా క్రియతే ఇతి ఇయం విభాషా అప్రాప్త విభాషా భవతి. యది అథవా యదా సర్వాదీనీతి నానువృత్తం పూర్వ విప్రతిషేధోపి నాశ్రీయతే తదా సర్వాదేః అసర్వాదేరపి ఉభయ ద్వితయాదేః సంజ్ఞా వికల్పః ఇతి ఉభయత్ర విభాషా భవతి. ప్రథమచరమేతి సూత్రే తయగ్రహణే అప్రాప్త విభాషయవా ఇతి సిద్ధాంతః. అప్రాప్తే అయచ్ ప్రత్యయాంతరం ఇతి ఉభాదుదాత్తో నిత్యం ఇతి సూత్రే తయస్యేతి నానువర్తతే ప్రత్యయాంతరం అయచ్ భవతి ఇది. ఏవంచ ఉభయశబ్దస్య తయ ప్రత్యయాంతత్వాభావాత్ ప్రథమచరమేతి వికల్పో న భవతి. తథా చ ద్వితయాది తయ ప్రత్యయాంతానాం అప్రాప్తే విభాషా ప్రథమచరమేతి. ఏవంచ ప్రథమచరమేతి తయ ప్రత్యయ విషయే ఇయం విభాషా అప్రాప్త విభాషా ఇది భవద్భిః మంతవ్యం. యది ఉభయశబ్దే
तय प्रत्ययः नास्ति अयं स्वतंत्र अयच् प्रत्ययः इति उच्यते तदा अयभोः टिड्ढाणे सूत्रेण ङीप् कथं भवति? टिड्ढाणै द्वयसच दघ्नच मात्रच तयप् ठक् ठै कै क्वरपः इत्यस्ति। इदानीम् उभयशब्दे तय प्रत्ययो नास्ति इत्युक्तौ कथं ङीप् भवति? उभयी इति रूपं कथं भवेत् इत्युक्तौ भाष्ये इदमुक्तं मा भूदेवं मात्रचः इत्येवं भविष्यति इति। प्रमाणे द्वयसच दघ्नच मात्रचः इति सूत्रे मात्र शब्दात् द्वित्रिभ्यां तयस्ययज्वा इति सूत्रे अयचः चकारेण प्रत्याहारः क्रियते मात्रच् इति। तस्य प्रत्याहार रूपस्य मात्रचः टिड्ढाणे सूत्रे मात्रच पदेन ग्रहणम्। अतः उभयी इत्यत्र ङीप् सिद्ध्यत्येव। अयभोः प्रत्याहाराश्रयणे कति तिष्ठन्ति इत्यत्र ङीप् कुतो न भवति इत्युक्तौ टिड्ढाणे सूत्रे अतः इत्यनुवर्तते। कति शब्दः अकारान्तः न भवति इति कृत्वा न दोषः। तैलमात्रा घृतमात्रा इत्यादौ त्रणः प्रत्याहारेण अग्रहणात् न दोषः इति मन्तव्यम्। एवम् अन्या अपि अप्राप्तविभाषाः बोद्धव्याः। प्राप्ते च इति अनन्तरं वार्तिकम्। विभाषा विप्रलापे इत्यत्र कथं प्राप्तविभाषा इति मया उपपाद्यते। प्रथमतः प्राप्ते च इति वार्तिकस्य अयमर्थः। इत उत्तरं प्रोच्यमानाः विभाषाः प्राप्तविभाषा भवन्ति। त्रिसंशयास्तु ता विभाषा भवन्ति प्राप्ते अप्राप्ते उभयत्र वा इति। विभाषा विप्रलापे अत्र प्राप्तविभाषा भवति। तथा हि अत्र व्यक्तवाचां समुच्चारणे इति एकं सूत्रं, विभाषा विप्रलापे इति अपरं सूत्रम्। व्यक्तवाचां समुच्चारणे इति सूत्रस्य अयमर्थः मनुष्यादीनां सम्भूयोच्चारणे वदेरात्मनेपदं स्यात् सम्प्रवदन्ते ब्राह्मणाः इति प्रयोगः। इदम् आत्मनेपदं सम्प्रवदन्ति खगाः इत्यत्र न प्रवर्तते। अनन्तरं विभाषा विप्रलापे इति सूत्रे व्यक्तवाचां समुच्चारणे इति सूत्रम् अनुवर्त्य व्यक्तवाचां सम्भूयोच्चारणे विरुद्धोक्ति विषये वदेरात्मनेपदं वा स्यादित्यर्थः क्रियते। तथा च विप्रवदन्ते विप्रवदन्ति वा वैद्याः इत्यत्र व्यक्तवाचां समुच्चारणे इति नित्यम् आत्मनेपद प्राप्तौ विभाषा विप्रलापे इति सूत्रेण विकल्पेन आत्मनेपदमिति प्राप्तविभाषा। यदि विभाषा विप्रलापे इति सूत्रे व्यक्तवाचामिति नानुवर्तते तदा सम्प्रवदन्ते ब्राह्मणाः इत्यत्र नित्यात्मनेपदविधिः सावकाशः। विप्रवदन्ते विप्रवदन्ति वा खगाः इत्यत्र विकल्पात्मनेपदविधिः सावकाशः। व्यक्तवाग्विषये विप्रवदन्ते ब्राह्मणाः इत्यत्र विकल्पप्राप्तौ। पूर्वविप्रतिषेधेन यदि नित्यात्मनेपदं स्वीक्रियते विकल्पस्य अव्यक्तवाग्विषये एव प्रवृत्तौ तत्र नित्यविधेरप्रवृत्य अप्राप्तविभाषात्वम्। अथवा विप्रवदन्ते ब्राह्मणाः इत्यत्र व्यक्तवाग्विप्रलापे परविप्रतिषेधेन विकल्पस्वीकारे प्राप्तविभाषा। अव्यक्तवाग्विप्रलापे तु अप्राप्तविभाषेति उभयत्र विभाषात्वं वा इति संशये प्राप्ते लक्ष्यानुसारेण अनुवृत्तेरेव स्वीकारेण प्राप्तविभाषात्वमिति सिद्धान्तः। तदेवोक्तं भाष्ये प्राप्ते व्यक्तवाचामिति वर्तते इति। एवमेव अन्या अपि प्राप्तविभाषाः बोद्धव्याः। उभयत्र इति अपरं वार्तिकम्।
इत उत्तरं प्रोच्यमानाः विभाषाः उभयत्र विभाषा भवन्ति त्रिसंशयास्तु ता विभाषा भवन्ति प्राप्ते अप्राप्ते उभयत्र वेति हृक्रोरन्यतरस्यामिति वार्तिकम् हृक्रोरन्यतरस्यामिति सूत्रे गतिबुद्धि प्रत्यवसानार्थ शब्द कर्माकर्मकाणां मणिकर्ता सणौ इति सूत्रम् अनुवर्त्य हृक्रोः क्वचित् गति प्रत्यवसानार्धाकर्मकत्वेन तत्रैव नित्यकर्मत्वे प्राप्ते एव विधीयमानायाः विभाषायाः प्राप्तविभाषात्वं भवति हृक्रोरिति सूत्रे गत्याद्यननुवृत्तौ पूर्वोक्त गत्याद्यर्थक हृक्रुभिन्न धातु प्रयोगे सावकाशायाः नित्यकर्म संज्ञायाः पूर्वोक्त गत्याद्यर्थक धातु भिन्न हृक्रोः प्रयोगे सावकाशायाः विभाषायाश्च गति प्रत्यवसानार्थाकर्मक हृक्रोः प्रयोगे प्राप्तौ पूर्व विप्रतिषेधेन नित्यकर्मत्वमेव यदि इष्टं तदा विभाषायाः गति प्रत्यवसानार्धाकर्मक भिन्न हृक्रोः प्रयोगे एव स्वीकरणीयतया तत्र नित्यसंज्ञायाः प्राप्त्यभावेन अप्राप्त विभाषात्वम् उक्तस्थले परविप्रतिषेधेन विभाषायाः स्वीकारे गति प्रत्यवसानार्धाकर्मक हृक्रु प्रयोगे प्राप्त विभाषा तद्भिन्न हृक्रु प्रयोगे अप्राप्त विभाषेति उभयत्र विभाषात्वमिति संशयः उभयत्र विभाषेति सिद्धान्तः प्राप्ते तावत् अभ्यवहारयति सैन्धवान् अभ्यवहारयति सैन्धवैः विकारयति सैन्धवान् विकारयति सैन्धवैः अप्राप्ते हरति भारं देवदत्तः हारयति भारं देवदत्तं हारयति भारं देवदत्तेन करोति कटं देवदत्तः कारयति कटं देवदत्तं कारयति कटं देवदत्तेन इति एवं अन्याः अपि उभयत्र विभाषाः बोद्धव्याः एवं रीत्या नवेति विभाषा इति सूत्रं संपूर्णतया मया अध्यापितम्।